श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीनिवासं जगन्नाथं पद्मावत्या विराजितं ब्रह्माद्यैर्विनुतं वन्दे कुलदेवं रमापतिम्। अभ्रमं भङ्गरहितं अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहं। चित्रैः पदैश्च गम्भीरैः वाक्यैर्माणैरखण्डितैः गुरुभावं व्यञ्जयन्ती भाति श्रीजयतीर्थवाक्। गुरुवादिध्वान्तरवये वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरवे नमोऽत्यन्तभयाणवे। व्यासराज श्रीमच्चरणैः विरचिते न्यायामृते प्रथमपरिच्छेदस्य उपान्तिमभागे विद्यमानम् अनिर्वाच्यत्वसाधक निषेधानुपपत्तिप्रकरणमधिकृत्य यथामति अत्र अनुवदामि। तत्र देहात्मैक्य अध्यासभङ्गप्रकरणपर्यन्तं व्यासतीर्थैः समर्थनं कृत्वा उक्तं जगतः अध्यस्तत्वाभावात् सत्यं जगत् इति उक्तं। देहात्मैक्य अध्यासभङ्गप्रकरणे अध्यासः न संभवति इति निरूपितम्। अध्यासः न संभवति इत्युक्ते तत्र दृग्दृश्ययोरपि आध्यासिकसम्बन्धः इति अद्वैतिना उक्तं, तदपि नास्ति इति तत्र सूचयन्तः व्यासतीर्थाः जगतः अध्यस्तत्वं नास्ति, सत्यमेव जगत् इति उपसंहारं कृतवन्तः। तदानीं तदुत्तरं प्रश्नः सञ्जातः, कथम् एवम् उच्यते, अनिर्वाच्यं खलु जगत् इति। अनिर्वाच्यं जगत् इत्युक्ते तर्हि तत्र लक्षणं किं, प्रमाणं किं तत्र इति क्रमेण तस्य खण्डनम् अनिर्वचनीयत्वम् अनिर्वाच्यत्वखण्डनं तदानीम् आरब्धम्। तत्र अनिर्वाच्यत्वस्य लक्षणं न सम्भवति इति प्रथमं खण्डनं कृतवन्तः। अनन्तरम् अनिर्वाच्यत्वसाधकं मानं किमपि नास्ति इति तदुत्तरं खण्डनम् आरब्धम्। अनिर्वाच्यत्वसाधकमानम् इत्युक्ते प्रत्यक्षं वक्तुं न शक्यते। आगमः उच्यते चेत् तस्य अर्थान्तरकल्पनं कथञ्चित् अस्माभिः कृतमेव, नाम सत्यत्वेन तस्य उपपत्तौ अनिर्वाच्यत्वपरत्वं न युक्तम् इति श्रुतिप्रकरणेषु बहुत्र एवम् उक्तम्। अवशिष्टम् अनुमानमेव। तर्हि अनुमानेन सिद्ध्यति इत्युक्ते अनुमानमपि नास्ति इति निराकृतम्। अद्वैतिनः भाट्टमतानुसारिणः इति कृत्वा अर्थापत्तिमपि पृथक् प्रमाणत्वेन ते स्वीकुर्वन्ति। अतः ख्यातिभादान्यतानुपपत्त्या जगतः अनिर्वचनीयत्वं सिद्ध्यति इत्यपि तैरुक्तम्। ख्यातिभादान्यतानुपपत्तिर्नाम सच्छेन्न भाद्येत असच्छेन्न प्रतीयेत इति तत्र एवम् अर्थापत्तिरस्ति। इत्युक्ते सतः पदार्थस्य निषेधः न सम्भवति, असतः पदार्थस्य प्रतीतिः न प्रतीतिर्न सम्भवति इत्युक्ते परोक्षरूपेण प्रतीतिर् सम्भवत्येव, परन्तु अपरोक्षाकारतया प्रतीतिर्न सम्भवति इति तत्र तात्पर्यम्। अतः इदानीं जगत् अथवा शुक्तिरजतं स्वीकुर्मः चेत् शुक्तिरजतम् अपरोक्षाकारतया प्रतीयते, अतः तन्न असत्। एवं शुक्तिरूप्यं भाद्यते, नेदं रजतं किन्तु असदेव रजतं प्रत्यभात् इति भादज्ञानमस्ति, अतः तस्य सत्यत्वमपि वक्तुं न शक्यते। अतः सद्विलक्षणत्वम् असद्विलक्षणत्वम्, अतः सदसद्विलक्षणत्वरूपम् अनिर्वाच्यत्वं यथा शुक्तिरजतस्य अस्ति तद्वदेव जगतः अपि अनिर्वाच्यत्वम् इति सः उक्तवान्। तदपि विशेषेण पूर्वस्मिन् प्रकरणे खण्डनं कृत्वा इदानीं नवीनाद्वैतिनः यद्वदन्ति तस्य खण्डनम् आरभन्ते। नवीनाः किं कुर्वन्ति इत्युक्ते ख्यातिभादान्यतानुपपत्तिर्मास्तु, केवलं भादान्यतानुपपत्तिव अनिर्वाच्यत्वं साधयितुं शक्यते इति नवीनाः आक्षिपन्ति। तस्य अयमाशयः इदानीं भादः नाम निषेधः, निषेधप्रतियोगित्वं यस्य वर्तते तदेव भाद्यत्वम् इति उच्यते। निषेधप्रतियोगित्वमेव भाद्यत्वम् इति अभिप्रायः। निषेधप्रतियोगित्वम् असतः वक्तुं न शक्यते।
कुतः असतः निषेधप्रतियोगित्वं वक्तुं न शक्यते इत्युक्ते निस्वरूपत्वादेव न शक्यते इति उत्तरं तत्र। असतः स्वरूपमेव नास्ति, अतः असन्तं पदार्थम् उद्दिश्य तत्र प्रतियोगित्वरूपधर्मः वर्तते इति कथं वक्तुं शक्यते? अतः तत्र सति तु अवश्यं वक्तुं शक्यते, सत्पदार्थस्य निषेधः नैव सम्भवति इति तु सिद्धम्। असतः अपि निषेधप्रतियोगित्वं न सम्भवति चेत् तर्हि निषेधान्यतानुपपत्त्यैव सदसद्विलक्षणत्वाख्यम् अनिर्वाच्यत्वं सिद्ध्यति इति नवीनानाम् आशयः। तदाशयं खण्डयितुम् इदानीं व्यासतीर्थाः पृच्छन्ति किमिह कथम् इति। नाम कथन्ता केयं कथन्ता इति सुधायां यथा पृच्छन्ति तद्वत् कथमिति किमिह अनुपपद्यमानत्वं। यतोहि असत्यत्वं नाम त्रैकालिकनिषेधप्रतियोगित्वमेव असत्यं, तद् अतिरिक्तं किञ्चित् नास्ति। अतः तद् त्रैकालिकनिषेधप्रतियोगित्वं प्रति प्रतिक्षेपकं न भवति असत्यं। तेन एवम् अनुमातव्यम्, असत् न निषेधप्रतियोगी, त्रैकालिकनिषेधप्रतियोगी न भवति, असत्वादिति वक्तव्यम्। तादृश निषेधप्रतियोगित्वप्रतिक्षेपकत्वम् असतः वक्तुं न शक्यते, यतोहि असत्वं नामैव निषेधप्रतियोगित्वं। तर्हि किं नाम तत्र अनुपपद्यमानत्वं भवति इति व्यासतीर्थैः उक्तं। तत्र इतः परम् अग्रे प्रतिबन्ध्या उत्तरं ते वदन्ति। नाम अत्र एवं भवान् वदति चेत् एवं वक्तुं शक्यते इति प्रतिबन्धे एव किञ्चित् कालम् उत्तरं बहु वदन्ति। तत्र निषेधप्रतियोगित्वं प्रति असत्वाभावः तन्त्रं प्रयोजकम् इति तेन अङ्गीकृतम्। यत्र असत्वं भवति तत्र निषेधप्रतियोगित्वं वक्तुं न शक्यते, अतः असत्वाभावः निषेधप्रतियोगित्वं प्रति प्रयोजकं तन्त्रम् इति तेन उक्तम्। तर्हि तत्र व्यासतीर्थाः पृच्छन्ति असत्वाभावस्य प्रयोजकत्वम् अङ्गीकर्तव्यं चेत् तद् गुरुभूतं, न सत् असत्। अतः असत्वस्य अभावः इति बहुपदार्थगर्भितमस्ति, तद् गुरुभूतं। तदपेक्षया सत्वमेव प्रयोजकमिति अङ्गीकुरु। यत्र सत्वं तत्र निषेधप्रतियोगित्वं न भवति, असत्वं यत्र भवति तत्र निषेधप्रतियोगित्वं न भवति। असत्वाभावः निषेधप्रतियोगित्वं प्रति प्रयोजकं, तदपेक्षया सत्वं प्रयोजकमिति स्वीकुरु। निषेधप्रतियोगित्वं प्रति सत्वं प्रयोजकम् इति उच्यताम् इति चेत् तर्हि ब्रह्मणि वादः, ब्रह्मण्यपि सत्वमस्ति। यदि सत्वं निषेधप्रतियोगित्वप्रयोजकमित्यङ्गीक्रियते तर्हि ब्रह्मण्यपि बाधः स्यात्, निषेधः स्यात्, तन्नोपपद्यते खलु इत्युक्ते तर्हि त्वत्पक्षेपि तत् समानम्। निषेधप्रतियोगित्वं प्रति असत्वाभावस्य प्रयोजकत्वं यदि अङ्गीकरोषि तर्हि त्वयापि ब्रह्मणि असत्वाभावः अस्ति इति तत्रापि निषेधप्रतियोगित्वम् अङ्गीकर्तव्यं भवति। अतः यथा अत्र अस्मिन् पक्षे वक्तुं न शक्यते तद्वदेव भवत्पक्षेपि वक्तुं न शक्यते इति एका प्रतिबन्धी दत्ता। किञ्च इदानीं सौहार्देन तस्य अद्वैतिनः कृते समाधानं वदन्ति। भोः, तत्र निषेधप्रतियोगित्वम् इति यः धर्मः, प्रतियोगित्वं विषयत्वम् इत्येते पदार्थाः धर्मिसत्ता निरपेक्षाः भवन्ति। धर्मिसत्तां न अपेक्षन्ते एते पदार्थाः। रूपादिवत् धर्मिसत्त्वसापेक्षत्वम् एतेषां न भवति इति आशयः। यथा रूपं धर्मिणं विहाय न तिष्ठति, एवमेव प्रतियोगित्वमपि धर्मिसत्ताम् अपेक्षते इति वक्तुं न शक्यते। असत्पदार्थेपि प्रतियोगित्वविषयत्वादयः धर्माः भवन्त्येव इति। यथा इदानीं घटस्य प्रागभावो वर्तते, प्रागभावदशायां घटे प्रतियोगित्वमस्ति, तदानीं सः घटः असदेव, तत्र प्रतियोगित्वम् इति धर्मः वर्तते। तद्वत् वक्तुं शक्यते इति व्यासतीर्थैः सौहार्देन तस्य उत्तरं दत्तं। तदुपरि सः पुनः कुसृष्ट्या तत्र युक्तिं प्रदर्शयति। प्रागभावदशायां घटस्य प्रतियोगित्वं सम्भवति। कुतः इत्युक्ते कदाचित् क्वचित् तत्र सतः एव असत्वं दृष्टमस्ति, अतः कदाचित् क्वचित् सतः असत्वं तस्यैव प्रतियोगित्वम् इति वक्तव्यम्। एवञ्च घटस्य कदाचित् क्वचित् सत्वमस्ति, अतः इदानीं प्रागभावदशायाम् असत्वेपि प्रतियोगित्वम् उपपद्यते। परन्तु शशविशानादीनां तु आत्यन्तिकम् असत्वमस्ति, कदाचित् क्वचित् सत्वमेव नास्ति तेषाम्।
अतः तत्र प्रतियोगित्वमिति धर्मः वक्तुं न शक्यते इति आशयः। तस्य प्रश्नः वर्तते। तत्र व्यासतीर्थः तर्हि एवं वदति चेत् अत्रापि उत्तरं न वक्तव्यं, प्रतिबन्धी एव वक्तव्या। कथम् इत्युक्ते तर्हि कदाचित् कुत्रचित् असतः एव सत्त्वमिति उच्यताम्, कदाचित् कुत्रचित् सतः एव असत्त्वमिति यथा भवान् वदति तद्वत् अहं वदामि, कदाचित् कुत्रचित् असतः एव सत्त्वम् इति उच्यतां। तर्हि ब्रह्म नित्यसर्वगतानां पदार्थानां सत्त्वमेव न सिद्ध्यति। कुतः तेषां कदाचित् कुत्रचित् असत्त्वं तु नैव वक्तुं शक्यते। अतः एवं भवता न वक्तव्यम् इति प्रतिबन्ध्या उत्तरं। तत्र सः समाधानं ददाति। तत्र सत्त्वं द्विविधम्, आत्यन्तिकं सत्त्वम् आत्यन्तिकं सत्त्वं कादाचित् सत्त्वम् इति, कादाचित्कसत्त्वम् इति द्वैविध्यं वर्तते। एवमेव असत्यत्वेपि द्वैविध्यं, कादाचित्क असत्यत्वम् आत्यन्तिकम् असत्यत्वम् इति द्वैविध्यं वर्तते। इदानीं घटादिषु तथा नास्ति। घटादयः न आत्यन्तिक सत्पदार्थाः, अतः तेषु उपपादयितुं न शक्यते। परन्तु शुक्तिरूप्यादौ शशविशानादौ वक्तुं न शक्यते इति चेत् तर्हि मत्पक्षेपि समानं। कदाचित् घटादौ असतः एव सत्त्वं दृष्टं, तस्यैव प्रतियोगित्वम् इति वक्तुं शक्यते। परन्तु त्रैकालिकं यत्र असत्त्वमस्ति तत्र प्रतियोगित्वं तत्रापि वक्तुं शक्यते। स्वभावः भिन्नः, उभयत्रापि एक एव रीत्या वक्तव्यम् इति नियमो नास्ति इति व्यासतीर्थाः वदन्ति। एवं स्वभावस्य भिन्नत्वेपि एकत्र दृष्टं स्वीकृत्यैव सर्वत्र वक्तव्यम् इति यदि भवान् आग्रहं करोति तर्हि ध्वंसः स्वादिकरणे प्रतियोगी सत्त्वसापेक्षः इति अत्यन्ताभावोऽपि तथा स्यात्। नाम ध्वंसस्य स्वादिकरणे प्रतियोगी सत्त्वम् अपेक्षते इत्युक्ते ध्वंसः तस्य स्वप्राक्काले प्रतियोगी सत्त्वम् अपेक्षते। एवमेव अत्यन्ताभाव ध्वंसे तथा दृष्टम्, एवम् अभावत्वसादृश्येन अत्यन्ताभावेपि प्रतियोगिसत्त्वसापेक्षत्वम् इति नियमः मया कल्प्यते इति वक्तुमपि शक्यते। स्वभावः भिन्नः इति तु भवान् अङ्गीकरोति, सर्वत्र समानं। कादाचित्कसत्त्वं कादाचित्क असत्त्वम्, आत्यन्तिकसत्त्वम् आत्यन्तिकासत्त्वम् इत्येतेषु स्वभाववैविध्यं भवान् अनङ्गीकृत्य आपादयति चेत् तर्हि मयापि ध्वंसस्य अभावत्वसादृश्येन अत्यन्ताभावोऽपि कदाचित् प्रतियोगिसत्त्वसापेक्षः स्यात् इति वक्तुं शक्यते। तर्हि एवम् अङ्गीकरोति चेत् कदाचित् किं भवति, तन्त्वादिष्वपि घटादीनाम् उत्पत्तिः स्यात् इति आपत्तिः। एवम् अत्यन्ताभावस्य स्वकाले प्रतियोगिसत्त्वसापेक्षत्वम् इति यद्दृष्टम्, अतः ध्वंसस्यापि तथा स्यात् इति आपादयितुं शक्यते। अत्यन्ताभावस्य स्वकाले प्रतियोगिसत्त्वम् अपेक्षते, नाम सः तार्किकरीत्या तु अङ्गीकृत्य इदानीं विचारः प्रचलति। तार्किकस्तु अत्यन्ताभावस्य स्वकाले प्रतियोगिसत्त्वं सः अङ्गीकरोति। देशान्तरे विद्यमानस्य घटस्यापि देशान्तरे सः अत्यन्ताभावम् अङ्गीकरोति। तद्वत् ध्वंसस्यापि स्यात्। देशान्तरे यस्य ध्वंसः जातः तस्यैव देशान्तरे विद्यमानत्वम् इति अत्यन्ताभावसादृश्येन अभावत्वसादृश्येन ध्वंसेऽपि तथा वक्तुं शक्यते इति दोषः भवति। अतः एवं वक्तुं न शक्यते असति प्रतियोगित्वं न भवति इति निरूपयितुं न शक्यते। किञ्च प्रतियोगिनः अवर्तमानत्वेपि प्रतियोगित्वरूपधर्मः बहुत्र दृष्टः अस्ति। कुत्र दृष्टम् इत्युक्ते शशविशानादीनां परोक्षज्ञानं प्रति विषयत्वमस्ति, तेनापि अङ्गीकृतं। शशविशानादीनाम् असत्पदार्थानाम् अपरोक्षज्ञानमेव सः निषेधति, न तु परोक्षज्ञानम्। एवञ्च शशविशानादीनां परोक्षज्ञानं सम्भवति इति कारणेन परोक्षज्ञानविषयत्वं तु शशविशानादीनामपि अस्ति एव। एवञ्च असत्पदार्थे विषयत्वरूपः धर्मः त्वयापि अङ्गीकृतः। किम् इतोपि असद्वैलक्षण्यं प्रति प्रतियोगित्वमस्ति। असद्वैलक्षण्यं वक्तव्यं, तत्र वैलक्षण्यप्रतियोगी भवति असत्। असतः अविद्यमानत्वेपि असद्वैलक्षण्यं वक्तव्यं चेत् भवान् अनिर्वचनीयत्वं नाम सदसद्विलक्षणत्वम् इति वदति। तत्र असद्वैलक्षण्यं प्रविष्टम्। असद्वैलक्षण्यं वक्तव्यं चेत् असति प्रतियोगित्वम् अवश्यं वक्तव्यमेव। किञ्च इदानीं बाधज्ञानमपि भवति।
नेदं रजतं किन्तु शुक्तिका एव इति बाधज्ञानं भवति. बाधज्ञाने प्रतियोगित्वं प्रविष्टं, बाधप्रतियोगित्वम् इति अस्ति. तस्य अविद्यमानपदार्थवृत्तित्वमेव वक्तव्यं. यदि बाधज्ञानेऽपि प्रतियोगित्वं नास्ति इति वदति चेत् तर्हि तद् बाधज्ञानं न भवति. बाधज्ञाने प्रतियोगित्वम् अस्ति परन्तु तदपि अविद्यमानम् असति इति वदति चेत् तर्हि बाधज्ञानं भ्रमज्ञानम् इति व्यवस्था एव न सिद्ध्यति इति क्लेशः भवति. अतः अविद्यमानेष्वपि पदार्थेषु प्रतियोगित्वम् इति धर्मः अवश्यं वर्तते एव इति वक्तुं शक्यते. किञ्च तत्र सः इतोपि अन्यद् वदति. अविद्यमानेषु पदार्थेषु प्रतियोगित्वम् अस्ति इति न वक्तव्यं, किन्तु विद्यमानेषु पदार्थेषु तत् प्रतियोगिकत्वम् अस्ति इत्येतावन् मात्रम् उच्यताम्. नाम इदानीम् असतः अभावः उच्यते. असतः यदा अभावः उच्यते तदानीम् असति प्रतियोगित्वम् इति धर्मः मास्तु, परन्तु असत्प्रतियोगिकत्वं तु अभावस्य वर्तते. इदं कथं भवति इत्युक्ते मे माता वन्ध्या इति वदेव भवति. व्याहतमिदम्. असत्प्रतियोगिकत्वम् अभावस्य अस्ति, परन्तु असति प्रतियोगित्वं नास्ति इति उच्यताम्. एवञ्च प्रतियोगित्वं न वक्तुं शक्यते इति प्रश्ने तर्हि तत्रापि तदेव समाधानम्. अस्तु, अङ्गीक्रियते, भवदुक्तरीत्यैव अस्माकमपि असत्प्रतियोगिकत्वम् अभावस्य कथञ्चित् आगतं. प्रतियोगित्वम् असति नास्ति चेदपि असत्प्रतियोगिकत्वं तु अभावस्य अस्ति इति असतः निषेधस्तु सम्भवत्येव इति त्वयैव दत्तोत्तरम्. अतः एवं रीत्या कुयुक्त्या तु तत्र वक्तुं न शक्यते इति प्रतिबन्ध्या उत्तरं दत्तम्. इदानीम् एतावता सः युक्त्या निषेधप्रतियोगित्वं न सम्भवति इति पृष्टे व्यासतीर्थैः तयैव युक्त्या प्रतियोगित्वादिकं सम्भवति इति समर्थितम्. इदानीं प्रतियोगित्वं नाम किम्? यस्मात् कारणात् प्रतियोगित्वम् एतादृशं, तस्मात् कारणात् प्रतियोगित्वम् असति न सम्भवति इति वक्तव्यम् इतः परम्. तदर्थं सः प्रयतते. प्रतियोगी नाम कः? स्वाभावविरहः एव प्रतियोगी. अभावविरहत्वं, स्वाभावविरहत्वं प्रतियोगित्वम् इति वक्तव्यम्. उदयनाचार्यैरुक्तं तत्र स्वाभावविरहत्वमेव प्रतियोगित्वम् इति उदयनाचार्यैः न्यायकुसुमाञ्जल्यादिषु तत्र उक्तमस्ति. अतः तदादाय स्वाभावविरहत्वं प्रतियोगित्वम् इति वक्तव्यं. तच्च असति न सम्भवति. कुतः न सम्भवति? स्वाभावविरहरूपत्वं नाम स्वरूपत्वं. निस्वरूपत्वादसतः प्रतियोगि तादृशं स्वरूपत्वरूपप्रतियोगित्वम् असति वक्तुं न शक्यते इति तु सुतराम् आगच्छत्येव इति प्रश्नः. तत्र व्यासतीर्थैः एवं सामान्यतया नैयायिकानां शैली अस्ति. अभावस्य अभावः प्रतियोगिस्वरूपः इति उच्यते. तथा स्वीक्रियते चेत् असति क्लेशः भवति इति उक्तम्. अतः व्यासतीर्थैः तत्र उक्तं इदानीं सादृश्यमस्ति, एवं पृथक्त्वमस्ति, संयोगसमवायादिकं वर्तते. तत्र सर्वत्र प्रतियोगित्वं नाम स्वाभावविरहात्मकत्वम् इति वक्तुं न शक्यते. अभावविरहात्मत्वं वस्तुनः प्रतियोगिता इति उदयनाचार्योक्तरीत्या प्रतियोगित्वम् एवं वक्तुं न शक्यते. सर्वत्र अनुगततया प्रतियोगित्वं नाम किम् इति पृष्टे अभावघटितं प्रतियोगित्वलक्षणं त्वया उच्यते चेत् सादृश्यं, पृथक्त्वं, संयोगः, समवायः इति सर्वत्रापि प्रतियोगित्वव्यवहारो वर्तते. कुत्रापि एतादृश अभावस्थले सम्भवति, परन्तु अभावातिरिक्तस्थलेषु कुत्रापि एवं व्यवहारः कर्तुमेव न शक्यते. अतः प्रतियोगित्वं नाम एतादृशं वक्तुं न शक्यते. तर्हि किं नाम धीरितिकारेण प्रतियोगित्वं नाम पृथक् पदार्थः इति स्वीकृतं. प्रतियोगित्वं नाम स्वरूपसम्बन्धविशेषः इत्यादिकम् उच्यते नैयायिकैः. परन्तु अत्र व्यासतीर्थैः सम्यगस्य लक्षणं कृतं. तज्ज्ञानहेतुज्ञानविशेषविषयत्वम् इदमेव प्रतियोगित्वं. तज्ज्ञानहेतुज्ञानविशेषविषयत्वम् इति प्रतियोगित्वस्य लक्षणं कृतं. नाम तज्ज्ञानं नाम यत्किञ्चित् ज्ञानं स्वीकर्तुं शक्यते. यत्किञ्चित् ज्ञानं स्वीक्रियताम्. अभावज्ञानं वा, सादृश्यज्ञानं वा, पृथक्त्वज्ञानं वा, सम्बन्धज्ञानं वा, यत्किञ्चित् ज्ञानं भवतु, तज्ज्ञानहेतुज्ञानविशेषविषयत्वम् इति उच्यते. इदानीम् अभावस्थलमेव स्वीकुर्मः.
अभावस्थले तु सभ्याम् अधिकरणप्रतियोगिभ्याम् अभावो निरूप्यते इति सम्प्रदायः वर्तते। एवञ्च अभावज्ञाननिरूपकत्वं नाम अभावज्ञानजनकज्ञानं भवति प्रतियोगिज्ञानम्। एवञ्च तज्ज्ञान हेतु ज्ञानविशेषविषयत्वम् इदमेव प्रतियोगित्वम् इति वक्तुं शक्यते। कुतः विशेषविषयत्वम् इति उक्तम् इत्युक्ते अधिकरणज्ञानमपि अभावज्ञानं प्रति निरूपकमेव, अतः तत्र अतिव्याप्तं भवति इदं लक्षणम्। अतः तन्निवर्तनाय विशेषविषयत्वम् इति प्रतियोगित्वलक्षणे एवम् उक्तम्। यदि आग्रहेण असतः एतादृशं प्रतियोगित्वं च असत्यपि वर्तते, तज्ज्ञानहेतुज्ञानविशेषविषयत्वं विषयत्वं तु परोक्षज्ञानस्य असति अङ्गीकृतमेव त्वयापि, अतः एतादृशं विषयत्वं तु वक्तुम् अवश्यं शक्यते खलु इति पृष्टेपि आग्रहेण असति प्रतियोगित्वं वक्तुं नैव शक्यते इति यदि वदति तर्हि मया उच्यते अभावावदित्वं प्रतियोगित्वम् इति उच्यताम्। भवता किं स्वाभावविरहात्मकत्वम् इति प्रतियोगित्वम् इत्यस्य व्याख्यानं कृतं, तन्मास्तु। मया उच्यते अभाव अवधित्वम्, अभावस्य अवधिः यः भवति स एव प्रतियोगी इति उच्यताम्। इदानीं प्रागभावेपि वा भवतु प्रध्वंसाभावेपि वा भवतु उत्तरावधिः भवति घटप्रागभावः इत्युक्ते उत्तरावधिः घटः भवति, घटप्रध्वंसः इत्युक्ते पूर्वावधिः भवति। एवञ्च अभावावधित्वम् इदमेव प्रतियोगित्वम् इति वक्तुं शक्यते। तथा उच्यते चेत् अत्यन्ताभावस्य निष्प्रतियोगिकत्वं भवति। कुतः अत्यन्ताभावस्य कदाचिदपि प्रतियोगी न भवति, त्रैकालिकाभावः इति कारणेन। एवञ्च निष्प्रतियोगिकत्वमेव नाम तस्य अभावस्य अवधिः न भवति। यथा घटप्रागभावस्य घटः अवधिः अग्रे भविष्यति, प्रध्वंसस्य तु पूर्वमासीत्, अत्यन्ताभावस्य कदापि न भवति इति कारणेन अत्यन्ताभावः निष्प्रतियोगिकः एव भवति इति। यद्यपि किम् अत्र का युक्तिः इत्युक्ते तेन किम् उक्तम्, अभावद्वयं प्रवेशितं, स्वाभावविरहरूपत्वम् इति उक्तं, तत्र अभावद्वयं प्रविष्टम्, अभावस्य अभावः इति प्रविष्टम्। अत्र अवधित्वम् उक्तम्, अत्र अभावद्वयप्रवेशो नास्ति। यद्यपि उत्तरावधित्व पूर्वावधित्व अन्यतरत्वं प्रविश्यते चेत् अत्रापि अस्माकं लक्षणेपि अभावद्वयं प्रविष्टमिति गौरवम् आपद्येत, परन्तु अत्र तद् लक्षणेन प्रविष्टमित्येव वक्तव्यम्। यदि तत् प्रविष्टं चेत् उभयत्रापि गौरवं समानम्, अतः तद् लक्षणेन प्रविष्टं केवलं स्वरूपतः वर्तते। अभावावधित्वम् इत्येव लाघवाद् वक्तुं शक्यते इति निष्प्रतियोगिकत्वम् इति आपादनं क्रियते। एवञ्च किं जातं, तज्ज्ञानहेतुज्ञानविशेषविषयत्वरूपं प्रतियोगित्वम् असत्यपि वर्तते। पूर्वोक्तरीत्या प्रागभावे घटस्य वर्तते सद्विलक्षणत्वं वक्तव्यं चेत् त्वयापि असद्विलक्षणत्वं वक्तव्यं चेत् त्वयापि असति प्रतियोगित्वं वक्तव्यं। भादज्ञाने निषेधप्रतियोगित्वम् असति अस्ति इति वक्तव्यम्। एवं रीत्या सर्वत्रापि असत्यपदार्थे प्रतियोगित्वधर्मः वर्तते इति तु समीचीनमिति निरूपितम्। एतावता प्रकरणमिदं समापनीयं स्यात्, परन्तु व्यासतीर्थः प्रसङ्गानुप्रसङ्गेन तत्र इतोपि असत्प्रतियोगिक अभावधीरेव न सम्भवति, असज्ञानं न सम्भवति इति तार्किकपक्षमादाय नैयायिकपक्षमादाय अद्वैतिभिः यः आक्षेपः क्रियते तस्यापि समाधानम् अत्र व्यासतीर्थैः उच्यते। तत्र इदानीं सः किं पृच्छति, अभावज्ञानं जायते, असदभावज्ञानं जायते, असद्विषयक अभावज्ञानं जायते। तत्र किम् अपेक्षते, प्रतियोगिज्ञानम् अपेक्षते। ज्ञानमिति उच्यते, न तु प्रतियोगिनः अनुभवः। प्रतियोगिज्ञानम् अनुभव स्मृति साधारणं ज्ञानम् अलं। प्रतियोगिज्ञानमस्ति चेत् अभावज्ञानं भवति। प्रतियोगिनः ज्ञानं सामान्यतया स्मृत्यात्मकं भवति सर्वत्र, विशेषस्थलेषु अनुभवोऽपि भवति, परन्तु सामान्यतया सर्वत्र स्मृतिज्ञानं भवति। यदा प्रतियोगिस्मरणमपेक्षते, स्मरणं नाम किम्, अनुभवजनितसंस्कारजन्यज्ञानं स्मृतिः। तर्हि असद्विषयक अभावज्ञानं जायते इति वक्तव्यं चेत् असतः स्मृतिः अङ्गीकर्तव्या, असतश्च अनुभवो नास्ति। अनुभवाभावात् कथम् असद्विषयकस्मरणम्, असज्ञाननिरूपकत्वम्
असदभावज्ञाने नास्ति न वक्तुं न शक्यते अतः असद्विषयकस्मरणाभावात् असद्विषयकम् अभावज्ञानं न सम्भवति इति प्रश्नः। असद्विषयकम् अभावज्ञानं इदानीं व्यासतीर्थैः निषेधप्रतियोगित्वं सम्भवति इति पर्यन्तं स्थापितं, तावता समापयितुं शक्यते, परन्तु यदा असद्विषयकं ज्ञानं न सम्भवति इति प्रश्नः तार्किकरीत्या उदेति तदानीम् असदभावज्ञानं नास्ति चेत् असद् निषेधप्रतियोगित्वं पुनः असतः नास्ति इति आयाति। अतः तद् न अवशिष्टं स्यात् इति कारणेन तस्यापि इदानीं खण्डनं कुर्वन्ति। प्रतियोगिस्मरणं भवदुक्तरीत्या न भवति इति सम्यक्, परन्तु प्रतियोगिनः अनुभवः अस्ति। कथम् इत्युक्ते शब्दाभासादिना अपि असदनुभवः वर्तते। अत्र एकः विशेषः श्रीनिवासतीर्थैः व्याख्याने लिखितः अस्ति। कः सः विशेषः इत्युक्ते इदानीं शब्दाभासादिना इत्युक्ते किमिति वक्तव्यं? शशशृङ्गम् इति शब्दः वर्तते। शशशृङ्गम् इति शब्देन यः कश्चन बोधः भवति तादृशबोधजन्यः आभासात्मकः ज्ञानविशेषः इति वक्तव्यं, परन्तु तद् न वक्तुं शक्यते। कुतः? शशशृङ्गपदस्य इदानीं शशशृङ्गम् इत्यत्र शशशृङ्गपदस्य शक्तिरस्ति वा? शशशृङ्गरूप असत्पदार्थे शक्तिग्रहः कथं वक्तुं शक्यते? वक्तुं न शक्यते। एवं लक्षण शक्तिरेव नास्ति चेत् शक्यसम्बन्धरूपा लक्षणा न वक्तुं शक्यते। यद्यपि एकदेशमादाय वक्तुं शक्यते, परन्तु तादृशम् अस्माभिः न स्वीक्रियते। सुप्तिगन्तं पदम् इत्यादि स्वीकारात् पृथक् पदं न भवति। शक्तं पदमिति नैयायिकवद् अस्माभिः न स्वीक्रियते। अतः शशशृङ्गम् इति मिलित्वा एकं पदम्। अतः तत्र शक्तेरेव अभावात् शब्दाभासजन्यम् असदनुभवः वर्तते इति, जन्यः असदनुभवः वर्तते इति कथं वक्तुं शक्यते इति प्रश्नः भवति। अत एव श्रीनिवासतीर्थैरत्र उक्तम्, अत्र शब्दाभासादिना इत्यत्र शब्दशब्देन पदं न स्वीकृतं, परन्तु वाक्यं स्वीकर्तव्यं। वाक्यं कीदृशम् इत्युक्ते शशीयं शृङ्गम् इति वाक्यं स्वीकर्तव्यं। शशीयं शृङ्गम् इति वाक्ये तु तादृशबोधः भवितुमर्हति। नाम इदानीं यौगिकस्थले पाचकः इति स्थले कथं बोधः भवति? पचदात्वर्थः पाकः, तत्र न्यूल् तृचौ इत्यनेन न्यूल् प्रत्ययः, योरणाकौ इति कर्तृर्थे अकप्रत्ययः, एवञ्च पाचकः इति रूपं सिद्ध्यति। तत्र पचदात्वर्थः पाकः प्रत्ययस्य कर्ता इति अर्थः, परन्तु तयोः मेलने पाककर्ता इति अर्थः अपूर्वः अर्थः यथा लभ्यते, तद्वदेव प्रकृतेपि शशीयम् इति पदस्य एकः अर्थः, शृङ्गम् इति पदस्य एकः अर्थः। तयोः मेलने शशशृङ्गम् इति शब्दाभासजन्यं ज्ञानं तु सम्भवत्येव। यथा वार्तिककारः कथयति, पाकं तु पचिरेवाह कर्तापि प्रत्ययोप्यकः, पाकयुक्तः पुनः कर्ता वाच्यो नैकस्य कस्यचित् इति तन्त्रवार्तिके उक्तं। कर्तारं प्रत्ययोप्यकः वदति, अतः पाककर्तृत्वरूपार्थबोधकत्वं तु कस्यापि नास्ति इति यथा वदति, तद्वदत्रापि स्वीकर्तुं शक्यते खलु इति प्रश्नः इति समाधानम्। अत्र अवान्तरशङ्का भवेत्। इदम् अत्र अयोग्यताज्ञानम् अस्ति। शशीयं शृङ्गम् इति वाक्यमिति स्वीकुर्मः, तर्हि तत्र योग्यता नास्ति। वह्निना सिञ्चति इतिवत् अत्र बाधितं, योग्यता नास्ति। अतः कथं शाब्दबोधः वक्तुं शक्यते? यस्मात् शाब्दबोधात् भवता संस्कारोऽपि उपपादयितुं शक्यते, स्मृतिज्ञानम् उपपादयितुं शक्यते इति प्रश्नः स्यात्। अत एव अस्माभिः योग्यताज्ञानस्य शाब्दबोधजनकत्वं न स्वीकृतम्, अयोग्यतानिश्चयस्य प्रतिबन्धकत्वमात्रं स्वीकृतम्। यथा तार्किकैः नवीः स्वीकृते तद्वदेव अस्ति अस्माकं मतेपि। तत्र अत एव प्रमाणपद्धतौ टीकाकृत्पादैः कथं योग्यतायाः लक्षणं निरुक्तम् इत्युक्ते, प्रतीतान्वयस्य प्रमाणाभादः योग्यता इति उक्तम्। प्रतीतान्वयस्य प्रमाणाभादः योग्यता। तर्हि अयोग्यताज्ञानं नाम प्रतीतान्वयस्य प्रमाणभादज्ञानम् अयोग्यताज्ञानम् इति वक्तव्यं। तर्हि अन्वयः प्रतीतः,
परन्तु तत्र बाधनिश्चय अयोग्यतानिश्चयः सञ्जातः। एवञ्च किं भवति प्रतिबन्धकत्वं नाम अत्र तदनुत्पादकत्वमेव प्रतिबन्धकत्वम् इति न, उत्पन्नेपि तस्मिन् अप्रामाण्य प्रतिपादनमपि तत्प्रतिबन्धकत्वमेव। अनुत्पादकत्वम् एकविधं प्रतिबन्धकं, परन्तु उत्पन्नेपि तत्र अप्रामाण्यं सम्पादनं यत् करोति तदपि प्रतिबन्धकम् इत्येव उच्यते। अत एव अस्माकं व्यवहारः वह्निना सिञ्चति इत्युक्ते बोधस्तु जायते, भवान् अप्रामाणिकं वदति इति वयम् उत्तरं वदामः। अस्माकं तु अन्वयो जातः, परन्तु सः अन्वयः बाधितः इति कृत्वा भवान् असद्वदति इति अस्माभिः वक्तुं शक्यते। बोधः एव न भवति इति चेत् तद्वाक्यं श्रुत्वा तूष्णीं सः तिष्ठति, वह्निना सिञ्चति इति वाक्यं श्रुत्वा। अतएव टीकाकृत्पादैः प्रतीतान्वयस्य इति पदं प्रयुक्तम्। एवञ्च शब्दाभासादिना शशीयं शृङ्गमित्यादि वाक्येन शशशृङ्गज्ञानं भवति, तेन संस्कारः, तेन प्रतियोगिस्मरणं, तेन असदभावज्ञानं भविष्यति। अतः अभावज्ञानम् असदभावज्ञानं नैव भवति। तस्मात् कारणात् निषेधप्रतियोगित्वं वक्तुं न शक्यते। निषेधो नाम अभावात्मकः, तत्प्रतियोगित्वं वक्तुं न शक्यते इति परम्परया अद्वैतिना यत् साधनीयमस्ति तद् न सम्भवति इति एकं समाधानं। किञ्च भ्रमविषयवच्च तत्र प्रामाणिकत्वं तस्य युक्तम् इति वदन्ति। अस्य कोऽभिप्रायः इत्युक्ते इदानीम् असद्विषयकं ज्ञानम् इति उक्तं, समीचीनं। तत्र असज्ञानम् अप्रामाणिकं नाम अविद्यमानम् इति वक्तव्यं। तत्र तात्पर्यं तस्य कुतः इत्युक्ते असतः अप्रामाणिकत्वात् निरूपकस्य अप्रामाणिकत्वे निरूप्यस्यापि अप्रामाणिकत्वं स्यात्। असज्ञानम् अस्ति इति एतावता परिश्रमेण निरूपितम् अस्माभिः, परन्तु सः पृच्छति असतः अप्रामाणिकत्वात् तद् निरूप्यस्य ज्ञानस्यापि अप्रामाणिकत्वमेव वक्तव्यम् इति प्रश्नः। तत्र व्यासतीर्थैः समाधानम् उक्तम्, अयं न महान् क्लेशः नास्ति। ब्रह्मज्ञानं यथा अस्ति, ब्रह्मज्ञाने विषयस्य अप्रामाणिकत्वं, परन्तु ज्ञानस्य तु प्रामाणिकत्वम् अस्ति। यतोहि अस्माकम् अनुव्यवसायः अस्ति, एतावन्तं कालं शुक्तिकामेव रजतत्वेन प्रतिपन्नोऽस्मि इति अस्माकम् अनुव्यवसायो वर्तते। अतः ब्रह्मविषयस्य अप्रामाणिकत्वेपि ब्रह्मज्ञानस्य यथा प्रामाणिकत्वं नाम विद्यमानत्वं, तद्वदेव असतः अप्रामाणिकत्वेपि असद्विषयकज्ञानस्य प्रामाणिकत्वं तु सम्भवति। प्रामाणिकत्वं सम्भवति नाम असज्ञानं भवति इति तात्पर्यं तत्र। तर्हि सा पुनः पृच्छति, तर्हि प्रमाणस्पृष्टत्वम् आगतम् असतः, भवता किमुक्तं? प्रामाणिकत्वं विद्यमानत्वं प्रमाणम् इति जातं। ब्रह्मज्ञानं तु प्रमाणं, प्रमाणं नाम विद्यमानम् इत्यर्थः जातः। तादृशज्ञानविषयत्वात् इदानीं सा किं चिन्तयति? ब्रह्मज्ञानविषयत्वादेव तस्य प्रामाण्यं स्यात् इति सा चिन्तयति। कथमित्युक्ते ब्रह्मज्ञानं प्रामाणिकमिति उक्तं, तर्हि प्रामाणिकज्ञाने यः विषयः सोऽपि प्रामाणिकः स्यादेव इति आच्छाद्य आपादनम्। एवमेव असज्ञानं प्रामाणिकमिति उच्यते चेत् असतः अपि असत्वम् अप्रामाणिकत्वं न प्रामाणिकत्वमेव आगच्छति इति मन्दाशङ्का। तस्य व्यासतीर्थैः समाधानम् उक्तं, केवलं प्रमाणस्पृष्टत्वं नाम प्रमाणविषयत्वमात्रं प्रामाणिकत्वे तन्त्रम् इति न वक्तव्यं, किन्तु सत्त्वप्रकारकतया प्रमाणस्पृष्टत्वमेव प्रामाणिकत्वे तन्त्रम्। असतः ब्रह्मविषयस्य उभयत्रापि प्रमाणस्पृष्टत्वम् अस्ति, तथापि तत्र किं नास्ति? सत्त्वप्रकारकतया प्रमाणस्पृष्टत्वं नास्ति। अतः तस्य प्रामाणिकत्वं वक्तुं न शक्यते इति पर्यन्तं जातम्। इदानीं तृतीयम् आक्षेपं सः प्रदर्शयति। उदयनाचार्यैः तत्र अनुपलब्धिविषये किञ्चिदुक्तमस्ति। तदादायापि असतः ज्ञानं न सम्भवति इति वदति, असतः निषेधः न सम्भवति इति सः वदति, वक्तुं प्रयतते। किम् इत्युक्ते उपलब्धिः इति एकः पदार्थः अनुपलब्धिः इति एकः पदार्थः वर्तते। भाट्टैः प्राभाकरैश्च अनुपलब्ध्याख्यं पृथक् प्रमाणम् अभावज्ञानं प्रति स्वीकृतमस्ति। नैयायिकेन किम् उच्यते? चक्षुरिन्द्रियेण अभावज्ञाने जननीये अनुपलब्धिः सहकारिणी इति सः वदति, नैयायिकः वदति।
अस्माकं तु सिद्धान्तः प्रमाणलक्षणे आचार्यरुक्तरीत्या यथायतं प्रत्यक्षेनापि भवति, अनुमानेनापि अभावज्ञानं भवति, आगमेनापि अभावज्ञानं भवति इति यथायोग्यं तत्र अभावज्ञानं प्रतियोगिनः यद् योग्यत्वं तदनुरोधेन तत्र अभावज्ञानं सम्भवति इति अस्माभिरुक्तं। परन्तु सः तत्र अनुपलब्धिमपि तत्र स्वीकरोति। तत्र अनुपलब्धौ केवलम् अनुपलब्धिः न योग्यानुपलब्धिः इति सः वदति। योग्यत्वं नाम किम् इति पृष्टे तत्र योग्यत्वं नाम प्रतियोगी तद्व्याप्य इतर प्रतियोग्युपलम्बकसामग्री इयमेव योग्यता इति सः वदति। उदाहरणार्थम् इदानीं घटाभावः इति वक्तव्यं चेत् यस्य अभावः उच्यते सः प्रतियोगी, एवञ्च घटः प्रतियोगी। तद्व्याप्यं भवति घटचक्षुः सन्निकर्षः। तदितर उपलम्बकसामग्रीकत्वमेव अनुपलब्धौ योग्यत्वम् इति वदति। इदानीं प्रतियोगिनः एव विद्यमानत्वे अनुपलम्बः वक्तुं न शक्यते, अतः प्रतियोगिनः अभावः प्रतियोगीतर इति विशेषणं वक्तव्यम्। अस्तु, प्रतियोगीतर उपलम्बकसामग्री समवदाने सति या अनुपलब्धिः इति उच्यते चेदपि घटचक्षुः सन्निकर्षः सामग्रीकोटौ प्रविष्टः। सामग्र्यां सत्यां नाम चक्षुस्सन्निकर्षरूपसामग्री सत्त्वे घटः अपि अस्ति इत्येव आगच्छति। तर्हि प्रतियोगीतर इति विशेषणं व्यर्थं स्यात्। अतः तत्र किं कर्तव्यं, प्रतियोगी तद्व्याप्य नाम यत्र यत्र घटचक्षुस्सन्निकर्षः तत्र तत्र घटः इति घटव्याप्यत्वं तत्र वर्तते, सन्निकर्षस्य वर्तते। अतः प्रतियोगी तद्व्याप्य इतर उपलम्भकसामग्रीकत्वमेव अनुपलब्धौ योग्यत्वम् इति तत्र समन्वयं कृतवान्। इदानीम् असतः अभावज्ञानं भवितव्यं चेत् योग्यानुपलब्धिः न भवति। अतः असद्विषयकम् अभावज्ञानं न सम्भवति इति सः वदति। कथम् इत्युक्ते इयं योग्यता या इदानीं निरुक्ता सा प्रमाघटिता नाम प्रमासामग्री एषा योग्यता। परन्तु भ्रमस्थले अथवा असत्स्थले दोषघटितसामग्री एव वक्तव्या भवति। दोषघटितसामग्री नाम तत्र प्रत्येकं स्थलेषु भिद्यते, एक एव अनुगतः दोषः वक्तुं न शक्यते। अतः सामान्यतया दोषघटितसामग्री असद्विषयकज्ञाने जननीये तत्र भवति इति अस्ति। इदानीं सः उदयनः वदति तत्र सामग्र्यां सत्याम् असतः अनुपलम्बः नास्ति, उपलम्बस्यैव सत्त्वात् इति वदति। अनुपलम्बदशायां च तज्ज्ञानसामग्रीरूपा योग्यतैव नास्ति इति कथम् असदभावदीः इति सः पृच्छति। इत्युक्ते अयमाशयः, इदानीं प्रतियोगी तद्व्याप्य नाम प्रतियोगी असत्, तद्व्याप्य नाम सन्निकर्षः, तदितर उपलम्बकसामग्री इत्यनेन दोषघटितसामग्री वक्तव्या। तादृशदोषघटितसामग्र्याः सद्भावे उपलम्बः एव भवति, अनुपलम्बः न भवति। कुतः इत्युक्ते दोषघटितसामग्र्याः बलवत्वात्। इदानीं शुक्तौ रजतं प्रतीयते। कथं प्रतीयते? दोषात् प्रतीयते, सन्निकर्षात् तु न प्रतीयते। रजतस्य विद्यमानत्वात् रजतेन्द्रियसन्निकर्षाद्वा शुक्तौ रजतं न प्रतीयते, परन्तु दोषवशादेव प्रतीयते। अतः प्रतियोगी तद्व्याप्य इतर उपलम्बसामग्री समवदाने इत्युक्ते दोषघटितसामग्र्याः सद्भावे तत्र अवश्यम् उपलम्बः एव स्यात्, अनुपलम्बः न स्यात्। अतः किं वक्तव्यं, सामग्री सद्भावे अनुपलम्बो नास्ति, अनुपलम्बे सति सामग्री नास्ति इति भवति। अनुपलम्बः अस्ति इत्युक्ते तर्हि दोषः नास्ति। प्रतियोगी तद्व्याप्य इतर उपलम्बकसामग्र्यां दोषः प्रविष्टः, दोषः नास्ति इति आयाति, यतोहि अनुपलम्बस्य सद्भावात्। अतः एवं योग्यता अस्ति चेत् भवद्भिः उदयनाचार्योक्तरीत्या योग्यता वर्तते चेत् अनुपलम्बः नास्ति, अनुपलम्बः वर्तते चेत् योग्यता नास्ति इत्येवं रीत्या उभयत्रापि क्लेशः अस्ति इति कारणेन असदभावदीरेव न सम्भवति इति श्लोकेन निरूपयति। दुष्टोपलम्बसामग्री शशशृङ्गादि योग्यता तस्यां नानुपलम्भोऽस्ति नास्ति सानुपलम्भने इति उदयनाचार्यं श्लोकः। तत्र व्यासतीर्थैः इदं सर्वम् अनूद्य खण्डनं क्रियते। अत्र व्यासतीर्थैः पृथक् किमपि नोच्यते।
प्रायः मया स्मर्यते इदं तर्कताण्डवे पुनः खण्डितम्। अत्र किं कुर्वन्ति इत्युक्ते मणिकारेण या योग्यता उक्ता तत्त्वचिन्तामणिकारेण सा एव योग्यता एतैरपि स्वीक्रियते, व्यासराजस्वामिभिरपि स्वीक्रियते। परन्तु एतादृशयोग्यता प्रथमपरिच्छेदे तर्कताण्डवे कुत्रचित् खण्डिता इति स्मरामि। परन्तु इदानीं तु सद्यः परमतम् आदाय अत्र समाधानं वदन्ति। कथम् इत्युक्ते योग्यता नाम भवन्निरुक्ता न सम्भवति। यदि तदुक्तरीत्या योग्यता वक्तव्या चेत् तर्हि संयोगध्वंसस्य प्रत्यक्षत्वं न सम्भवति इति आपत्। इदं सर्वं मणिकारेण तत्र उक्तमेव, तदेव अत्र अनुवदन्ति। इत्युक्ते संयोगस्य ध्वंसः यः भवति तस्य प्रत्यक्षं कथं भवति, तस्य अप्रत्यक्षत्वं नाम तस्य ज्ञानाभावः इति वक्तव्यं। तादृश अभावज्ञानं वक्तव्यं चेत् पुनः तदुक्तरीत्या योग्यानुपलब्धिः वक्तव्या। योग्यानुपलब्धौ च योग्यता प्रविष्टा, सा च प्रतियोगी तद्व्याप्येतर उपलम्बक सामग्री इति उक्तम्। इदानीं प्रतियोगी भवति संयोगः, संयोगध्वंसः, तस्य अभावज्ञानम् उच्यते। एवञ्च प्रतियोगी भवति संयोगः, तस्य व्याप्यः भवति संयोगसन्निकर्षः। तदितर इति कथनेन संयोगव्याप्यसन्निकर्ष तदितर इति शब्देन तत्र संयोगिनः अपि प्रत्यक्षं प्रविष्टमस्ति सामग्र्यां। कुतः सम्बन्धज्ञानं प्रति यावत् सम्बन्धिज्ञानं कारणं, सम्बन्धप्रत्यक्षे यावत् सम्बन्धिप्रत्यक्षं कारणम् अथवा यावत् सम्बन्धिज्ञानं कारणम् इति अस्ति। एवञ्च इदानीं अत एव वायुवनस्पतिसंयोगः न प्रत्यक्षः। तत्र वृक्षस्य वायुः यदा प्रहरति, वृक्षे वायुः यदा सञ्चरति तदानीं सः संयोगः, वायुरपि द्रव्यं वृक्षोऽपि द्रव्यम्, अथापि तयोः संयोगः न प्रत्यक्षः। कुतः यावत् सम्बन्धिप्रत्यक्षत्वं सम्बन्धप्रत्यक्षे तन्त्रम् इति स्वीकृतम्। अतः यथा तत्र तद्वत् प्रकृतेऽपि संयोगस्थले संयोगिनः घटध्वंसः उक्तः, एवञ्च संयोगिनः घटस्य प्रत्यक्षं भवेत्, परन्तु न भवति। भवति चेत् संयोगः अस्ति इति आगच्छति, अनुपलम्बः न भवति। अतः प्रतियोगी तद्व्याप्य इतर उपलम्भक सामग्री इति कथनेन संयोगी रूपसामग्री अपेक्षते, सा च नास्ति। अस्ति चेत् उपलम्बः एव भवति, अनुपलम्बः यतो सम्बन्धी भवति चेत् सम्बन्धः न भवति इति वक्तुं न शक्यते। अतः तत्र एवं रीत्या योग्यता भवता वक्तुं न शक्यते, अन्यादृशमेव वक्तव्यम्। अन्यादृशं किम् इत्युक्ते सत्त्वप्रसञ्जनप्रसञ्जितप्रतियोगिकत्वम् इति उच्यते। नाम तर्किता या सत्त्वं, प्रतियोगिनः सत्त्वं, तत्प्रसञ्जनप्रसञ्जित उपलब्धिप्रतियोगिकत्वम्, उपलब्धिरूपप्रतियोगिकत्वम् अनुपलब्धौ विशेषणम्। अत्र अनुपलब्धिः इत्युक्ते योग्यानुपलब्धिः इत्युक्ते योग्यस्य अनुपलब्धिः योग्यानुपलब्धिः इति न वक्तव्यम्। योग्यस्य अनुपलब्धिः योग्यानुपलब्धिः इति षष्ठी तत्पुरुषसमासः स्वीक्रियते चेत् जलपरमाणु पृथिवीत्वाभावः प्रत्यक्षः स्यात्। कथं? योग्यस्य अनुपलब्धिः इति उक्तं, नाम योग्यस्य इति षष्ट्यर्थः प्रतियोगित्वम्। पृथिवीत्वाभाव प्रतियोगिकः जलपरमाणौ तत्र ज्ञानं भवत्येव। कुतः? योग्यं तत्, योग्यं नाम तदिन्द्रिययोग्यं, चक्षुरिन्द्रिययोग्यं पृथिवीत्वं। या तत्र येनेन्द्रियेण यज्ञानं भवति तेनेन्द्रियेणैव तन्निष्ठा जातिरपि तदभावश्च गृह्यते इति न्यायेन पृथिवी चक्षुरिन्द्रिययोग्या चेत् पृथिवीत्वमपि चक्षुरिन्द्रिययोग्यमेव। अतः तत्र पृथिवीत्वं योग्यं, तस्य अनुपलब्धिः इत्युक्ते जलपरमाणुवपि पृथिवीत्वाभावः ज्ञायेत, परन्तु तद् न ज्ञायते। जलपरमाणु पृथिवीत्वं नास्ति इति ज्ञानं कस्यापि नास्ति, आनुमानिकं स्यात्, परन्तु प्रत्यक्षं न भवति, अभावज्ञानम्। अतः योग्यस्य अनुपलब्धिः न इति न, योग्याचासौ अनुपलब्धिश्च इति कर्मधारय समासः वक्तव्यः। तदानीं योग्यत्वं नाम तर्कितप्रतियोगिसत्त्वप्रसञ्जनप्रसञ्जितप्रतियोगिकत्वम् इति वक्तव्यम्। इदानीं जलपरमाणु पश्यामः चेत् तर्कितं प्रतियोगिनः सत्त्वम् इति कथनेन पृथिवीत्वं स्वीक्रियते। यद्यत्र पृथिवीत्वं स्यात् तर्हि उपलभ्येत इति वक्तव्यं, परन्तु वक्तुं न शक्यते। कुतः? जलपरमाणोः अयोग्यत्वात्, नाम जातिप्रत्यक्षे व्यक्तेर्योग्यत्वं तन्त्रं,
अत एव जलपरमाणोः अप्रत्यक्षत्वादेव पृथिवीत्वाभावः नैव तत्र वक्तुं शक्यते। यदि स्यात् तर्हि उपलभ्येत इति आपादयितुं न शक्यते। यथा तत्र मुक्तावल्याम् उच्यते गुरुत्वाभावादिकं न तत्र अभावप्रत्यक्षयोग्यम् इति वदति। यतोहि गुरुत्वं प्रत्यक्षस्य विषयः नास्ति, तदभावः प्रत्यक्षेन गृह्यते इति यथा वक्तुं न शक्यते। तद्वत् पृथिवीत्वं यद्यपि योग्यं तथापि जलपरमाणु तदयोग्यम्। अत एव तस्य आपादनं कर्तुं यद्यत्र अत्र स्यात् पृथिवीत्वं यदि स्यात् तर्हि उपलभ्येत इति न आपादनं, पृथ्वीत्वं यद्यत्र स्यात् तर्हि अत्र उपलभ्येत इत्येव आपादनम्। अतः अत्र इति विशेषणेन अस्मिन् अधिकरणे पृथ्वीत्वम् अयोग्यं, पृथिव्यां पृथ्वीत्वं योग्यम्, अतः अत्र न सम्भवति इति जातम्। एवमेव संयोगस्थलेपि पूर्वोक्तदोषः वारयितुं शक्यते। कथं? यद्यत्र घटभूतल संयोगः स्यात् तर्हि उपलभ्येत, संयोगः उपलभ्यते एव। ज्ञानं यावत् सम्बन्धिज्ञानं भवति चेत् सम्बन्धज्ञानं प्रत्यक्षं भवति इति स्वीकारात् उपलभ्येत इति आपादयितुं शक्यते। अतः क्लेशो नास्ति, अत्रापि क्लेशो नास्ति। एवमेव असत्स्थलेपि वक्तुं शक्यते यद्यत्र शशशृङ्गं स्यात् तर्हि उपलभ्येत इति आपादयितुं शक्यते। कुतः इत्युक्ते शशशृङ्गे शृङ्गत्वमस्ति, शृङ्गं महत्त्वसमानाधिकरण उद्भूतरूपवत् प्रत्यक्षे महत्त्वसमानाधिकरण उद्भूतरूपम् अपेक्षते। शृङ्गत्वादेव महत्त्वसमानाधिकरण उद्भूतरूपं तत्र भवति। अतः यद्यत्र शशशृङ्गं स्यात् तर्हि उपलभ्येत इति आपादनम् अवश्यं कर्तुं शक्यते। अतः एतादृश योग्यता घटित अनुपलब्धिरेव अभावं प्रति कारणम्। एतादृश योग्यानुपलब्धिश्च असत्यपि वक्तुं शक्यते इति कृत्वा असद्विषयकज्ञानम् अवश्यं भविष्यति इति उदयनाचार्योक्तं दूषणं न सम्भवति इति उक्तम्। तदुपरि एकः प्रश्नः तैः कृतः भवतु, परन्तु प्रतियोगी प्रत्यक्षम् अभावप्रत्यक्षे तन्त्रम् इति वदामः इति चेदपि तदपि न वक्तुं शक्यते। यतोहि प्रतियोगिनः प्रत्यक्षम् अभावप्रत्यक्षे तन्त्रम् इति वदता त्वया अभावशब्देन अभावसामान्यं स्वीकृतम्। अभावः द्वेधा वर्तते, सामान्यतया द्वेधा वर्तते, अन्योन्याभावः संसर्गाभावः इति। अन्योन्याभावे भवान् प्रतियोगिप्रत्यक्षम् अपेक्षते इति वदति वा, अथवा अत्यन्ताभावे नाम संसर्गाभावे प्रतियोगिप्रत्यक्षम् अपेक्षते इति वदति वा इति प्रश्ने सः अन्योन्याभावे इति वदति चेत् तर्हि क्लेशः। कुतः इत्युक्ते स्तम्भे पिशाचप्रतियोगिकभेदज्ञानम् अस्ति, पिशाचस्य प्रत्यक्षत्वं न भवति। अतः स्तम्भः पिशाचो न इति प्रत्यक्षं तु नैव सम्भवति, तत्र क्लेशः भवति। अतः अन्योन्याभावे प्रतियोगिप्रत्यक्षं कारणम् इति वक्तुं न शक्यते। तर्हि अत्यन्ताभावे वदामः प्रतियोगिप्रत्यक्षम् अत्यन्ताभावं प्रति कारणम् इति उच्यते चेत् तर्हि जलपरमाणौ पृथिवीत्वाभावः प्रत्यक्षः स्यात्। पृथिवीत्वं तु प्रत्यक्षयोग्यमेव, अतः तत्प्रत्यक्षम् अस्ति इति कारणेन जलपरमाणौ पृथिवीत्वाभावस्य प्रत्यक्षत्वं स्यात् इति आपादनं कृतम्। एवम् उक्त्वा व्यासतीर्थाः पृच्छन्ति कथं शशशृङ्गं नास्ति, शशविषाणं नास्ति, शुक्तिरजतं नास्ति इति अभावदीः कथं भवति? अस्माभिस्तु व्यवह्रियते, ज्ञानं यथा अस्ति तदनुगुणमेव अस्माकं व्यवहारो वर्तते। ज्ञाने यदा ज्ञानं यदाकारं भवति तद् परं प्रति वक्तुमेव अस्माभिः शब्दप्रयोगः क्रियते। तदानीं शशशृङ्गं नास्ति, शुक्तिरजतं नास्ति इति अस्माभिः यदा व्यवहारः कथं कर्तुं शक्यते? यदि असद्विषयकं ज्ञानमेव न सम्भवति चेत् व्यवहारः कथम् उपपद्यते इति प्रश्नः। तत्र मणिकारः प्रविशति। इदानीम् एतावता उदयनाचार्यः दूषितः, इदानीं तत्त्वचिन्तामणिकारः वदति सत्यं शशशृङ्गं नास्ति इत्यभावदीः सम्भवति, तथापि तत्र कः अभिप्रायः तस्य इत्युक्ते शृङ्गे शशीयत्वं नास्ति इत्यर्थः। शशशृङ्गं नास्ति इत्यस्य तत्र शृङ्गे शशीयत्वं नास्ति इत्यर्थः कल्पनीयः। एवञ्च शृङ्गे शशीयत्वं तु प्रसिद्धम्, अन्यत्र प्रसिद्धं, शृङ्गं तु प्रसिद्धमेव, अतः शृङ्गे शशीयत्वं नास्ति इत्येव अर्थः इति सः वदति। कुतः इत्युक्ते तस्य अभिप्रायः एवमस्ति, अभावज्ञानं विशिष्टवैशिष्ट्यावगाहि मर्यादां नातिरिच्यते इति तत्र न्यायः वर्तते।
अभावज्ञानं विशिष्टवैशिष्ट्यावगाहि बोधमर्यादां नातिरिच्यते इति न्यायः। इदानीं यदा घटाभावः उच्यते तदानीं घटत्वावच्छिन्नस्य विशिष्टस्य प्रतियोगितासम्बन्धेन अभावः वक्तव्यः। एवमेव शशीयत्वविशिष्टशृङ्गस्य अभावः वक्तव्यश्चेत् विशिष्टस्य वैशिष्ट्यं प्रतियोगितासम्बन्धेन वक्तव्यं, परन्तु तत्र विशिष्टं न सिद्ध्यति। शशीयत्वविशिष्टं शृङ्गं तु न भवति खलु। अतः तत्र शशशृङ्गं नास्ति इत्यत्र शृङ्गे शशीयत्वं नास्ति इत्येव अर्थः कल्पनीयः इति व्यधिकरणप्रकरणस्य अन्ते सः मणिकारः निरूपयति। अतः तद्रीत्या वक्तुं शक्यते खलु इति प्रश्ने व्यासतीर्थैः यथा पूर्वम् अत्र दूषणम् उच्यते, नाम भवता तार्किकेन अप्रसिद्धविशेष इदानीं विषकलिततया पदार्थान् स्वीकृत्य भवान् प्रतीतिम् अन्यथा व्याख्यातवान्, परन्तु भूः शशशृङ्गोल्लिखिता भूत्वादिति अप्रसिद्धविशेषणत्वस्य उदाहरणं त्वया दीयते। तत्रापि अप्रसिद्ध अस्माभिस्तु अप्रसिद्धविशेषणत्वं दोषः इति न स्वीकृतं, स्वीकर्ता तु भवान्। भवतां मते तु एकम् उदाहरणं प्राचीनैः मणोऽपि वर्तते इदम् उदाहरणं। तत्र कथम् इदं दत्तं, तत्रापि विषकलिततया शशशृङ्गम् उल्लिखितत्वम् इति रीत्या विषकलिततया पदार्थात् प्रसिद्धिं सम्पाद्य तत्रापि अप्रसिद्धविशेषणत्वं दूषणं न इति वक्तुं शक्यते। अतः सर्वत्र एवं रीत्या विषकलिततया पदार्थग्रहणे दोषः स्यात् इति। किञ्च अन्यदपि एकम् उदाहरणं वदन्ति, तत्र गवी शशशृङ्गं नास्ति इति अस्माकं प्रतीतिरस्ति। गवी शशशृङ्गं नास्ति इति प्रतीतिरस्ति। तस्य गोर्थः गवादिकरणक शशशृङ्गाभावः अस्ति इत्यर्थः। तर्हि तत्र कथं प्रतीतिम् अन्यथा उपपादयितुं शक्यते? शशशृङ्गं नास्ति इत्यत्र कथञ्चित् वक्तुं शक्यते, शशशृङ्गं नाम शशीयं शृङ्गं, नीलोघटः इति वत् शशीयं शृङ्गम् इति वक्तुं शक्यते पदस्य, परन्तु तथा वक्तव्यं। परन्तु शशे शृङ्गं शशशृङ्गम् इत्यपि कृत्वा शशशृङ्गं नास्ति इत्युक्ते शशशृङ्गं नास्ति इति वक्तुं शक्यते। गवी शशशृङ्गं नास्ति इति प्रयोगे वक्तुं न शक्यते, यतोहि अधिकरणत्वं कुत्र प्रतीतं? गवी एव प्रतीतं, शृङ्गे तु न प्रतीतं, तद् समासघटकमस्ति। इदम् अत्र अधिकरणत्वम् अत्र विशेष्यमस्ति, गोपदार्थे विशेष्यतया नाम अधिकरणत्वे गोपदार्थः विशेषणतया अन्वितः। तत्र पुनः भवता अन्यदेकं विशेषणम् अस्ति इति वक्तुं न शक्यते। अधिकरणत्वं गवी एव अस्ति, तत्र नास्ति। एकदेशान्वयः स्वीकर्तुं न शक्यते। चैत्रस्य गुरुकुलम् इत्यादि सापेक्षस्थले एकदेशान्वयः स्वीक्रियते, परन्तु सर्वत्र एकदेशान्वयः अत्र वक्तुं न शक्यते। अतः सप्तमी अनुपपत्तिः गवी शशशृङ्गं नास्ति इति स्थले। एवमेव व्यासतीर्थैः अन्यदपि सौहार्देन उच्यते। अस्तु, शृङ्गे शशीयत्वं नास्ति इत्येव प्रतीतेरन्यथा व्याख्यानं करोतु भवान्, परन्तु यदा भूतले शशशृङ्गं नास्ति इति वदति तदानीं तत्र कः विशेषः, तत्र कः निषिध्यमानः कः इत्युक्ते शशशृङ्गस्य संसर्गः निषिध्यते। यथा भूतले घटो नास्ति इत्यत्र घटसंसर्गः निषिध्यते, अप्रामाणिकस्य निषेधः। तद्वदेव इह शशशृङ्गं नास्ति इत्यत्र शशशृङ्गं नास्ति इत्यत्र उपपादनं करोति चेदपि इह शशशृङ्गं नास्ति इत्यत्र संसर्गस्य निषेधः अवश्यं वक्तव्यः, तच्च अप्रामाणिकम्। अतः कथञ्चित् असतः निषेध्यत्वं तु आगच्छत्येव इति उक्तम्। एवञ्च निषेध्यत्वम् असतः आगच्छति, तद्विषयकं ज्ञानं निषेधज्ञानमपि असतः सम्भवत्येव इति व्यासतीर्थैरुक्तम्। किञ्च गोशृङ्गं नास्ति इति वत् शशशृङ्गं नास्ति इति प्रतीतिरपि एतावद् व्याख्यया, अन्यथा न उपपादयितुं शक्यते। तत्र सः वदति पृच्छेत्, तत्र व्यधिकरणग्रन्थे व्याप्तिलक्षणानि उक्त्वा साध्याभावदवृत्तित्वं, साध्यवद्भिन्नसाध्याभावदवृत्तित्वं, साध्यवत्प्रतियोगिक अन्योन्याभाव सामानाधिकरण्यं, सकलसाध्याभावनिष्ठात्यन्ताभावप्रतियोगित्वं, साध्यवदन्यावृत्तित्वम् इत्यादि पञ्चलक्षणानि उक्त्वा इदं भेदघटितम् अभावघटितं च लक्षणम् एतादृश केवलान्वयस्थले अव्याप्तं भवति इति वदति। अतः तादृशदोषवारणार्थं सौन्दलोपाध्यायमतमादाय अत समवायितया वाच्यत्वाभावः घटे एव प्रसिद्धः इति ग्रन्थमारभते। आरभ्य सः किम् अन्ते उपसंहरति, प्रतियोगिवृत्तिश्च धर्मः न प्रतियोगितावच्छेदकः इति उपसंहरति।
नाम प्रतियोगी व्यधिकरणः धर्मः प्रतियोगी तावच्छेदकतया न प्रतीयते इति तन्मतं। तद् कुतः वदति? प्रतियोगी समानाधिकरणः धर्मः एव ग्राह्यः। एवञ्च किं भवति? प्रतियोगितावच्छेद समान प्रतियोगिनी विद्यमान प्रतियोगितावच्छेदकावच्छिन्न प्रतियोगी ज्ञानमेव अभावज्ञानं प्रति कारणं। प्रतियोगिनी अविद्यमान प्रतियोगितावच्छेदकावच्छिन्न प्रतियोगी ज्ञानम् अभावज्ञानं न जनयति इति वदति। एतावत्पर्यन्तं किमर्थं गन्तव्यं? केवलं प्रतियोगी ज्ञानम् अलमिति उच्यताम् इति प्रश्ने निर्विकल्पकादपि अभावदी स्यात्। प्रतियोगी ज्ञानमित्युच्यते। इदानीं स्मरणेषु क्लेशो नास्ति। अस्माकम् अभावज्ञानस्य कारणत्वं यदा नियन्त्र्यते तदानीं सर्वत्र तद् अनुगतं स्यात्। इदानीं घटस्य स्मरणं जातं तदनन्तरम् अभावज्ञानं भवति चेत् तत्र निर्विकल्पकस्मरणम् इत्यादिकं सः न अङ्गीकरोति। प्रत्यक्ष एव निर्विकल्पकज्ञानम् अङ्गीकरोति। तादृशप्रत्यक्षस्थलेपि कदाचित् निर्विकल्पकज्ञानपर्यन्तं जातं, तदनन्तरं सः ततो निवृत्तः, तदुत्तरं सविकल्पकज्ञानं न जातम्। अन्यत्र अदृष्टस्य वस्तुनः प्रथमवारं यदा पश्यति तदानीं सविकल्पकज्ञानपर्यन्तं जातं चेत् तदुत्तरं सः अन्यत्र सः पदार्थः नास्ति इति अभावं प्रत्येति। परन्तु अन्यत्र अदृष्टस्य वस्तुनः प्रथमवारं यदा सः पश्यति केवलं निर्विकल्पकज्ञानपर्यन्तं जातं, तदनन्तरं सविकल्पकं न जातं, मनःप्रणिधानं नासीत्, अन्यत्र सः दृष्टवान्, तस्य ज्ञानमेव न जातं, परन्तु निर्विकल्पकपर्यन्तं जातम्। अतः तस्मादपि प्रतियोगिज्ञानं तु इदानीं जातम् इति कारणेन अभावज्ञानं स्यात्। अतः सर्वत्र अनुगततया तत्र कार्यकारणभावसंरक्षणार्थं प्रतियोगिनी विद्यमान प्रतियोगितावच्छेदकावच्छिन्न प्रतियोगी ज्ञानम् इति वक्तव्यम्। तत्र श्रीनिवासतीर्थैः व्यासतीर्थैः तदेव उच्यते, प्रतियोगिनी विद्यमानम् इति मास्तु, प्रतियोगितावच्छेदकावच्छिन्नमित्येव भवतु, प्रतियोगिनी विद्यमानम् इति विशेषणं मास्तु, तद् गौरवम् एवमपि भवितुमर्हति। शब्दाभासादिनापि इदं ज्ञानं सम्पादयितुं शक्यते। ज्ञानं तु न भवति इति वदति भवान्, शब्दाभासादिना अस्माभिः पूर्वम् उपपादितमस्ति। प्रतियोगी नाम वाक्यरूपं स्वीकर्तव्यं, पदरूपं न स्वीकर्तव्यम् इति पूर्वमेव उक्तं। शशीयं शृङ्गम् इति वक्तव्यं, शशशृङ्गम् इति न भवति, शब्दशब्देन वाक्यं गृहीतम्। एवञ्च एतादृशशब्दाभासादिनापि ज्ञानं अस्माकं प्रमात्मकं ज्ञानम् इति नोक्तं, ज्ञानं प्रसिद्ध्यति तावदेव। एवञ्च व्यधिकरणधर्मावच्छिन्नज्ञानमपि प्रसिद्ध्यति इत्येव उक्तं। तदेव कदा दीरितिकारेणापि अग्रे व्यधिकरणे उक्तं, यद्ययं लोकानां स्वारसिकः प्रत्ययः तर्हि गीर्वाणगुरुणापि अशक्यवारणः इति तेन तत्र उक्तम्। अतः सम्भवत्येव। एवञ्च निषेधप्रतियोगित्वं तत्र अस्ति इति वक्तव्यं। यदि पुनः आग्रहेण भवान् तद् नास्ति एवमेव इति उच्यते, एवं तत्र अपरिगणय्य, तर्हि तन्तुषु पटो नास्ति इति प्रतीतिरस्ति, प्रागभावप्रतीतिः। तन्तुषु पटो नास्ति, प्रागभावो वा प्रध्वंसाभावो वा इति निश्चयं तत्र पूर्वमेव अस्माकं ज्ञानं न भवति। घटो पटो नास्ति इत्येव ज्ञानं भवति। तत्र सामग्र्यन्तरसमवदानदशायाम् अयं प्रागभावः इति निश्चयो भवति, अथवा ध्वंससामग्रीदशायाम् अयं ध्वंसः इति ज्ञानं भवति। सामान्यतया आरम्भे पटो नास्ति इत्येव ज्ञानं भवति। तत्रापि अस्माभिः यथा शृङ्गे शशीयत्वं नास्ति इति उच्यते, तद्वत् तन्तुषु पटो नास्ति इत्यस्य तन्तुसमवेते पटत्वं नास्ति इति उच्यताम्। तथापि मया वक्तुं शक्यते, तन्तुसमवेते पटत्वं नास्ति। एवमपि पटस्य प्रागभावः उपपादितो भवति। तन्तुसमवेते पटत्वं नास्ति इत्युक्ते अनेनापि पटस्य प्रागभावः रक्षितः एव भवति। तन्तुसमवेतः पटः इत्यपि स्वीकर्तुं शक्यते, अथवा तन्तुसमवेतः अस्माभिः आपादनकाले कथम् आपाद्यते गुणादिकमादायापि तद् वक्तुं शक्यते। अतः त्वया तथा उच्यते चेत् अहमपि एवमेव वदामि, अत्रापि एवं वक्तुं शक्यते। अतः तेन किं तत्र उत्तरं वक्तव्यं? तथा नास्ति। यत्प्रतीतं यत्र यद्विशेषणतया यत्र यदवच्छेदकतया यद्यत् प्रविष्टं तत्तत् तथैव व्याख्येयम्, अन्यथा कर्तुं न शक्यते। प्रतीतेरन्यथा उपादनं न कर्तव्यम् इति यदि सः वदेत् तर्हि अस्माकमपि तदेव समानं। शशशृङ्गं नास्ति इति प्रतीतिरस्ति चेत् शशीयत्वं तत्र अवच्छेदकम् इति अवश्यं वक्तुं शक्यते, क्लेशो नास्ति इति वदन्ति। एवमेव तत्र
भूतले घटो नास्ति इति धियः संसर्गाभावविषयकत्वम् इति वक्तव्यं। तत्र तार्किकोक्तरीत्या अत्यन्ताभावविषये घटस्यैव अत्यन्ताभावः अयं गृह्णाति इति न वक्तव्यं। तत्र सत्यनाथस्वामिभिः सर्वैरपि तत्र प्रौढिवादेन घटस्यैव अत्यन्ताभावः वक्तुं शक्यते इति लिखितम्। अथापि अत्र स्पष्टं व्यासतीर्थैः भूतले घटो नास्ति इति प्रतीतेः घटसंसर्गाय विषयः न तु घटो विषयः इति उच्यते। तत्र अयम् उदयनाचार्येणापि उक्तम्, इह भूतले घटो नास्ति इत्यत्र संयोगः निषिध्यते इति उदयनोक्तेः इति लिखन्ति। कथम् इत्युक्ते इदानीं भूतले घटबुद्धिः या वर्तते सा तत् संसर्गविषयिनी, संसर्गविषयिन्यपि घटविषयिन्यपि इह भूतले घटो अस्ति इति उच्यते। तस्यैव यदा निषेधः क्रियते तदानीं तत्र पूर्वज्ञाने यत् प्रतीतं तदपि तत्र विषयत्वेन प्रविशति। तदानीं किं भवति इत्युक्ते घटस्य संसर्गः निषिध्यते इत्युक्ते तद्विशिष्टं, घटसंसर्गः इति विशिष्टं। तत्र निषेधे प्रसृते लोहितोष्णीषाः ऋत्विजः प्रसरन्ति इतिवत् लोहितोष्णीषन्यायेन अथवा शिकीद्वस्तः इत्यादि न्यायेन घटे निषेध्यत्वं न पर्यवस्यति। आरम्भे तु विशिष्टेव निषेधः, परन्तु प्राप्ताप्राप्तविवेकन्यायादिना अस्माभिः दृश्यते चेत् घटः प्रामाणिकः, तस्य निषेधो नास्ति, तर्हि संसर्गे विशेष्ये एव तत्र निषेधः भवति इति निषेधः तत्र पर्यवस्यति। अत एव अस्माकं प्रतीतिः कथमस्ति, इह भूतले घटः, इह भूतले घटो नास्ति इति इत्येव प्रतीतिः। घटो अस्ति इति प्रतीतिरस्ति व्यवह्रियते, परन्तु कुत्र इति अनन्तरं समनन्तरम् अवश्यं प्रश्नः भवति। घटो अस्ति इति उच्यते, कुत्र इति प्रश्नः अवश्यं भवति। तत्र तु अत्र इति समाधानम् उच्यते। एवमेव घटो नास्ति इत्युक्ते कुत्र इति प्रश्नः अवश्यं भवति। एवञ्च संसर्गविषयकत्वं तस्य अवश्यं वक्तव्यमेव इति तत्र व्यासतीर्थैः उक्तम्। किञ्च अत्र वर्धमानमतं खण्डयित्वा प्रकरणमेवं समापयन्ति व्यासतीर्थाः। तत्र वर्धमानमिश्रैः अत्यन्ताभावस्य विषये एवम् उक्तं, नाम अत्यन्ताभावः घटात्यन्ताभावः एव वक्तव्यं, घटसंसर्गाभावः इति न वक्तव्यं। घटात्यन्ताभावः इति उक्तेपि तर्हि किं भवति, घटस्य अत्यन्ताभावः सर्वत्र भवति। इदं मुक्तावल्यादिषु प्रश्नः भवति खलु, तद्वदेव सः अपि वदति। घटात्यन्ताभावः इत्युक्तं चेत् घटस्य अत्यन्ताभावः सः सर्वत्रैकालिकः भवति, तर्हि घटकाले कुतः सः न प्रतीयते इति प्रश्ने कृते तत्र सम्बन्धो नास्ति इति सा वदति। सम्बन्धः कः अत्र इत्युक्ते तत्र संयोगध्वंसादिः सम्बन्धः इति सा वदति। नाम इदानीं घटाभावः वर्तते, घटात्यन्ताभावभूतलयोः कः सम्बन्धः, घटप्रतियोगिकसंयोगध्वंस एव सम्बन्धः। इदानीं घटसत्त्वदशायां घटः यदा आनीतः तदानीं तादृशसंयोगध्वंसः नास्ति, संयोग एव अस्ति। अतः तदानीं घटाभावः विद्यमानोऽपि न प्रतीयते इति सः समाधानं वदति। तत्र दिनकर्यादिषु अन्यथा उक्तं, घटकालः प्रविष्टः, सम्बन्धतया घटकालः प्रविशति, सः इदानीं नास्ति इति कारणेन इति तत्र समाधानम् उक्तं। परन्तु एषस्तु घटसंयोगध्वंसस्य सम्बन्धत्वं स्वीकरोति। एवञ्च तादृशसम्बन्धः इदानीं नष्टः इति कारणेन तदानीं न प्रतीयते, अतः घटात्यन्ताभावे वक्तव्यम् इति उक्तं। तत्र आदिपदं प्रयुक्तं, संयोगध्वंसादिः इति उक्तं। तस्य कोऽभिप्रायः, संयोगध्वंसादिः इतिवत् संयोगप्रागभावोऽपि स्वीकर्तव्यः। अन्यथा किं भवति, घटः वर्तते, घटः ततः अपसृतः, तदानीं संयोगध्वंसः अस्ति, अभावः प्रतीयते। परन्तु घटस्य आनयनात् पूर्वम् अभावप्रतीतिस्तु वर्तते, सा उपपादनीया। तदानीं संयोगध्वंसः नास्ति, यतोहि संयोगः भाविकालीनः। अतः संयोगध्वंसस्य सम्बन्धत्वे अभावभूतलयोः घटानयनपूर्वकाले घटाभावदीः न स्यात्। अतः तदानीं किं वक्तव्यं, घटप्रागभावध्वंसः इति वक्तव्यं। संयोगध्वंसः इतिवत् संयोगप्रागभावः इति वक्तव्यं। संयोगप्रागभावध्वंसः न, संयोगप्रागभावः इति वक्तव्यं। यथा संयोगस्य ध्वंसः तद्वत् संयोगस्य प्रागभावोऽपि सम्बन्धः इति वक्तव्यम्। अत एव आदिपदं तत्र प्रयुक्तम्। अतः एवं रीत्या उपादयितुं शक्यते खलु इति प्रश्ने तत्र
इदम् एकम् उपपादनम्। अन्यत् सः वदति प्रतियोगिभेदेन यथा अभावाः भिद्यन्ते प्रतियोगितावच्छेदकभेदेनापि अभावाः भिद्यन्ते। नात्र सम्बन्धरूपमवच्छेदकं विवक्षितं, सम्बन्धरूप अवच्छेदकमपि प्रदर्शितं, परन्तु धर्मरूपमवच्छेदकमपि स्वीकृत्य भेदः वक्तव्यः इति कण्टकोद्धारकाराः प्रदर्शयन्ति। इदानीं तत्र प्रागभावप्रध्वंसाभावयोः सम्बन्धावच्छिन्नत्वं न स्वीक्रियते, कैश्चित् न स्वीक्रियते, केचन स्वीकुर्वन्ति, परन्तु न स्वीक्रियते इति मतमादाय यतोहि संयोगेन घटध्वंसः संयोगेन घटप्रागभावः इति तु प्रतीतिर्नास्ति इति कारणेन सम्बन्धावच्छिन्नत्वं केचन नाङ्गीकुर्वन्ति। तन्मतं समीचीनम् इतिवत् कण्टकोद्धारकाराः किं कुर्वन्ति, अत्र प्रतियोगितावच्छेदकधर्मभेदमादाय अत्र अभावभेदं वदन्ति, परन्तु श्रीनिवासतीर्थाः वदन्ति प्रतियोगितावच्छेदकधर्ममादाय अभावभेदः न वक्तुं शक्यते इति वदन्ति। तन्मते कथम् इत्युक्ते, नाम कण्टकोद्धारकाराः किं कुर्वन्ति, प्रागभावदशायां प्रतियोगितावच्छेदकं किम् इत्युक्ते घटत्वं न, तत्र प्रागभावदशायाम् उत्तरकालावच्छिन्नं घटत्वं प्रतियोगितावच्छेदकम्, प्रध्वंसाभावदशायां पूर्वकालावच्छिन्नं घटत्वं प्रतियोगितावच्छेदकम् इति वक्तव्यमिति वदन्ति। एवञ्च धर्मभेदमादाय ते वदन्ति। श्रीनिवासतीर्थास्तु किं कुर्वन्ति, तथा मास्तु, तत्र सम्बन्धभेदः एव वक्तव्यः, धर्मभेदः वक्तुं न शक्यते इति तेषाम् अभिप्रायः वर्तते। एवञ्च एवं रीत्या प्रतियोगितावच्छेदकभेदादिना वक्तुं शक्यते इति कारणेन अयं चतुर्थः अभावः इति उच्यते। संयोगध्वंसादिविशिष्टः यः संयुक्तः अभावः सः चतुर्थः। तृतीयः घटात्यन्ता प्रागभाव प्रध्वंसाभाव अत्यन्ताभावः। चतुर्थः अभावः घटात्यन्ताभावः उत्पादविनाशशाली संयुक्ताभावः इति सः वदति, वर्धमानमिश्रः वदति। तत्र इति पक्षद्वयं वदति। पूर्वस्तु पक्षः एवम्, इदानीम् एषः पक्षः, पक्षद्वयमपि व्यासतीर्थाः खण्डयन्ति। एवं वक्तुं शक्यते, परन्तु क्लेशः भवति। किम् इत्युक्ते घटात्यन्ताभावस्य केवलान्वयित्वं भवति। कुतः इत्युक्ते इदानीं सर्वत्र घटात्यन्ताभावो अस्ति, घटात्यन्ताभावः सर्वत्र अस्ति। घटकाले कुतः न प्रतीयते इत्युक्ते सम्बन्धविशेषं भवान् कल्पितवान्, संयोगध्वंसादि संयोगप्रागभावादि इति उक्तवान्। परन्तु कपालेषु यदा घटो नास्ति इति उच्यते तदानीं कपालेषु घटात्यन्ताभावः इति नोच्यते, कपालेषु घटप्रागभावः घटध्वंसः इति उच्यते। घटात्यन्ताभावः कपाले नैयायिकेन नाङ्गीकृतं, तर्हि तत्रापि घटात्यन्ताभावः अङ्गीक्रियतां, घटात्यन्ताभावम् अङ्गीकुरु। कुतः, तत्र घटात्यन्ताभावस्य विद्यमानत्वे तत्रैव घटः उत्पद्यते, तत्र कथं घटाभावप्रतीतिः इत्युक्ते तत्रापि सम्बन्धं निवेशय, आश्रयाश्रयीभावः सम्बन्धः इति स्वीकरोतु। तत्र घटसत्त्वकाले आश्रयाश्रयीभावध्वंसः यः सम्बन्धः, तत्र यथा संयोगध्वंसः, एवमेव अत्र समवायध्वंसो वा अथवा समवायस्थाने आश्रयाश्रयीभावध्वंसो वा स्वीकृत्य तत्रापि घटकाले कपालेषु अत्यन्ताभावदीः नास्ति, तत्र घटस्य नाशे सति अत्यन्ताभावदीः भवति इति कृत्वा कुत्रापि प्रागभाव प्रध्वंसाभावौ उपपादयितुम् अपेक्षा नास्ति, किञ्च अत्यन्ताभावस्य केवलान्वयित्वं सिद्ध्यति। कपाले वक्तव्यं प्रागभावः प्रध्वंसो वा, तत्र अत्यन्ताभावमादाय एव समवायध्वंसः समवायप्रागभावः इति वक्तुं शक्यते। घटस्य प्रागभावः इत्यादिकं न अपेक्षते तत्र, अतः एक एव घटात्यन्ताभावः सर्वत्र उपयोक्तुं शक्यते इति। प्रागभावोऽपि मास्तु घटस्य, प्रध्वंसाभावोऽपि मास्तु, अत्यन्ताभाव एव अलं, तस्य च केवलान्वयित्वं। यतोहि कपालेऽपि अभावः, अन्यत्र सर्वत्रापि घटाभावः वर्तते इति कारणेन तस्य केवलान्वयित्वं स्यात् इति। एवम् अतः वर्धमानमिश्रैरुक्तरीत्या यस्मात् कारणात् तद् नास्ति, एवमेव एतद् सम्बन्धखण्डनं जातम् इति कारणेन एतादृशसम्बन्धविशिष्टः उत्पादविनाशशाली चतुर्थः अभावः वर्तते इति कथनमपि अयुक्तमेव इति। चतुर्थोऽपि अभावः खण्डितो भवति इति कारणेन अतः ध्वंसप्रतियोगित्वम् इदं सर्वं कुतः प्रसक्तानुप्रसक्ततया आरब्धम् इत्युक्ते
नवीनैः ख्यातिवादान्यतानुपपत्तिर्मास्तु निषेधान्यतानुपपत्त्यैव अनिर्वाच्यत्वं देहात्मैक्याध्यासभङ्गप्रकरणे जगतः अनद्यस्तत्वात् सत्यत्वम् इति संवृतम् उपसंवृतम्। तत्र प्रश्नः आरब्धः किमर्थम् अनिर्वाच्यत्वम् अस्ति खलु जगतः इति। तत्र अनिर्वाच्यत्वं नाम किमिति लक्षणादिकं खण्डयित्वा अग्रे तस्य प्रमाणं किम् इत्यादिकम् अनुमानं प्रमाणं तत्सर्वं खण्डितम्। तत्सर्वं खण्डयित्वा अग्रे ख्यातिभादान्यतानुपपत्त्या अनिर्वाच्यत्वं सिद्ध्यति इति उक्तं तदपि खण्डितं। नवीनास्तु परं बाधान्यतानुपपत्त्या एव अनिर्वाच्यत्वं सिद्ध्यति इति यदुक्तं तदपि खण्डितम्। अतः जगतः अनिर्वाच्यत्वं नास्ति, सत्यासोऽस्य महिमा इति श्रुत्युक्तरीत्या भगवतः जगत्सृष्ट्यादिकर्तृत्वं सत्यमेव इति व्यवस्थापितं व्यासतीर्थैः। श्रीकृष्णार्पणमस्तु।